आयुगबान्धवीयोगपुष्पमण्डलपुष्पामि समाप्रवणां नानाफलपरिफलपत्रपुष्पामि समाप्रामहां पुष्पैः सम्पूजयामि। ॐ सोमनाथे सोमाय कमला कमलाय यदा स्थानं समाप्राणाय पूर्वाः। ॐ अष्टमन्त्रेण प्रोक्ष्य अवगुण्ड्यनाम्। ॐ ग्रीं नागाशक्तिभ्यो नमः। ॐ ग्रीं आनन्दाय नमः। ॐ ग्रीं धर्माय नमः। ॐ ग्रीं धर्मगन्धाय नमः। ॐ ग्रीं वैराग्याय नमः। ॐ ग्रीं नैषत्याय नमः। ॐ ग्रीं भत्वाय नमः। ॐ ग्रीं पद्मश्री। ॐ तत्पुरुषाय तथा वक्रदण्डाग्रिजं तन्नां औविदात्तं समाप्लवगां। तत्पुरुषाय तथा वक्रदण्डाग्रिजं तन्नो समाप्लवगां। तत्पुरुषाय तथा वक्रदण्डाग्रिजं तन्नो आवगनाथं समाप्लवगां। तत्पुरुषाय तथा वक्रदण्डाग्रिजं तन्नो वर्णाय नमः। नमः कालगोलकाय पुत्राणि नमो नमः। गणपति बिंबे बच्चे नमो नमः। अच्युतानि मेघदानि पुष्पामि समाभ्राणाय नमो नमः। ॐ तत्पर्यायोत्तमम्। ॐ ध्याङ्लोलोकनं सुगन्धिशाग्रेशं रूपं नम्बल्लिका देवदेवं समाप्राणाय नमो नमः। ॐ हरगरप्या सरसरप्या सहस्रप्या ॐ देवदेवं समाप्राणाय नमो नमः। ॐ ऐं श्रीं क्लीं क्लीं ऐं श्रीं क्लीं क्लीं कृष्णाय गोविन्दाय गोविन्द वल्लभाय परमाय परमपुरुषाय परमात्मे परम यन्द्र दन्द्र दन्द्र उचित परमपुरुषे बालादित्ये सुकृष्णाय नमः। ॐ ऐं श्रीं क्लीं क्लीं ऐं श्रीं क्लीं क्लों ऐं क्लीं ऐं श्रीं क्लीं क्लों ऐं श्रीं क्लीं क्लों ऐं महागणपति वत्से नमो नमः।